प्रकाशः अत्र भवतां स्वागतम्। एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अथ वार्ताः प्रमुखाः। शुभेन्दुः अधिकारी अद्य प्रातः पश्चिमबङ्गालराज्यस्य मुख्यमन्त्रिपदाय अनुकुर्यात् शपथवचनम्। एतदवसरे प्रधानमन्त्रिणं मोदिनं समेत्य एनडीए इति संयुतेः अपि वरिष्ठनेतारः स्युः तत्र उपस्थिताः। तमिलनाडुराज्ये टीवीके इति दलस्य विजयस्य शपथवचनेषु द्वैधीभावः इदानीमपि अस्ति भावितः। अधुना पर्यन्तं तेन राज्यपालाय न समर्पितं बहुमताङ्कसमर्थनं। वीसीके इति दलस्य समर्थने अपि स्यात् अद्य निर्णयः। विदेशमन्त्रिणः डॉक्टर एस जयशंकरस्य त्रिनिदाद टोबैगो इत्यस्य संसदि कमला प्रसाद बिसेसर इत्यनया विहितं स्वागतम्। अथ असौ तत्रत्य प्रतिनिधिसभायाः प्रमुखान् अपि मिलितवान्। राष्ट्रपतिः ट्रम्प इत्यसौ नवप्रस्तावे अद्य चिरं रात्रौ यावत् ईरानदेशस्य प्रत्युत्तरं प्रतीक्षते। संयुक्तराज्यामेरिकादेशः ईरानदेशाय अस्त्रसम्बद्धसाहाय्येषु प्रापणाय 10 जनेषु निर्माणेषु च विहितः अस्ति प्रतिबन्धः। सिमरनजीत कौरः साहिल इत्याभ्यां लक्ष्यवेधः विश्वचषकप्रतियोगितायाः उपान्त्यचक्रे नियतं स्वस्थानम्। अनेन भारतमपि पदकप्रतियोगितायामपि अस्ति प्रवर्तमानम्। अथ वार्ताः विस्तरेण। पश्चिमबङ्गालराज्ये बहुमतेन विजयं प्राप्य भाजपादलेन तावत् मुख्यमन्त्रिपदाय नामघोषणा विहिता अस्ति। भाजपादलीयविधायकानां समुपवेशने शुभेन्दुः अधिकारी मुख्यमन्त्रिपदाय चितः, यस्य समुद्घोषणा गृहमन्त्री अमितशाहः स्वयं विहितवान्। तावत् शुभेन्दुः अधिकारी राज्यपालं सम्मिलितवान्। अथ अद्य प्रातः प्रायः 11 वादने कोलकातानगरस्य ऐतिह्ये ब्रिगेड परेड इत्यभिधे प्रसिद्धे प्राङ्गणे तदीयः शपथग्रहण समारोहः स्यात्, यत्र प्रधानमन्त्रिणं समेत्य भाजपादलस्य अथ एनडीए इति संयुतेः अनेके वरिष्ठाः नेतारः तत्र उपस्थिताः स्युः। तमिलनाडुराज्ये टीवीके इति दलस्य विजयस्य शपथवचनेषु द्वैधीभावः इदानीमपि अस्ति भावितः। अधुना पर्यन्तं तत्र राज्यपालाय असौ न बहुमताङ्कसमर्थनं समर्पितवान्। वीसीके इति दलस्य समर्थने असौ अद्य निर्णयं प्रस्तुयात्। अवधातव्यमस्ति यत् चलच्चित्रपटलस्य अभिनायकः अथ इदानीं जननायकः सिद्धः टीवीके इति दलस्य प्रमुखः विजयः शुक्रवासरे राजभवनं गत्वा राज्यपालं सम्मिल्य राज्ये नवं प्रशासनं विधातुं आधिकारिकतया प्रस्तावं प्रस्तुतवान् आसीत्। किन्तु विजयस्य राज्यपालसम्मेलनं समर्थनपत्रसमर्पणं च विज्ञाय तत्र उपस्थितेषु सहस्रशः जनसमर्थकेषु थलापति थलापति इति उच्चोद्घोषै महान् उत्साहस्तु वीक्षितः। परन्तु एएमएमके इत्यस्य विधायकः एस कमराजः लुप्तः ख्याप्यते स्म, यतः राजभवने बहुमतं न सिद्धमिति। ततः पुनः असौ चेन्नईनगरतः प्रत्यावर्तितः। केन्द्रीय रक्षामन्त्री राजनाथ सिंहः जयपुरे सेनायाः दक्षिण-पश्चिम कमाण्ड् इत्येतस्मिन् मुख्यालये संयुक्तसैन्यनायकानां सम्मेलने भागं गृहीतवान्। एतस्मिन् सम्मेलने सेनात्रयस्यापि अधिकारिणः सम्मिलिताः अभवन्। तत्र असौ सिन्दूराभियानस्य प्रथमवर्षपूर्तौ सिन्दूराभियानम् आश्रित्य प्रायः 27 कलात्मकम् एकं चलच्चित्रकं प्रवर्तितवान्, यद्धि भारतीयसैन्यस्य साहसम् अनुशासनं च प्रकाशयति। विदेशमन्त्री डॉक्टर एस जयशंकरः त्रिनिदाद टोबैगो देशस्य आधिकारिकयात्रायाम् अस्ति। तावत् तत्रत्यः विदेशमन्त्री सीन सोवर्ष इत्यसौ विदेशमन्त्रिणः एस जयशंकरस्य भव्यं स्वागतं विहितवान्। स्वयात्रावधौ विदेशमन्त्री डॉक्टर एस जयशंकरः त्रिनिदाद टोबैगो देशस्य ध्वजारोहणसमारोहे अपि सम्मिलितः अभवत्। अथ राष्ट्रं प्रति स्वश्रद्धाभावम् अभिव्यक्तवान्। अत्रावसरे त्रिनिदाद टोबैगो देशस्य प्रधानमन्त्रिपदासीना कमला प्रसाद बिसेसर इत्यसौ
भारतेन सह स्वसम्बन्धानां प्रशंसां कृतवती। एतेन साकमेव विदेशमन्त्री डॉक्टर जयशंकरः सीनेट इत्येतस्य अध्यक्षेण वेड मार्क इत्येतेन अथ प्रतिनिधिसभायाः अध्यक्षेण जगदेव सिंहेन समं मेलनम् अपि अकरोत्। केंद्रीय ऊर्जा मंत्री मनोहर लालः रुड़की स्थिते भारतीय प्रौद्योगिकी संस्थाने सेंटर फॉर रेगुलेटरी अफेयर्स इत्याख्यस्य कार्यक्रमस्य उद्घाटनम् अकरोत्। एषः हि केंद्र फोरम ऑफ रेगुलेटर्स IIT रुड़की इत्यनयोः संस्थानयोः संयुक्तोपक्रमः अस्ति, यस्य उद्देश्यं देशस्य विद्युत्क्षेत्रगतायाः नियामकीय व्यवस्थायाः सुदृढीकरणं वर्तते। अत्रावसरे केंद्रीय मंत्री कथितवान् यत् तीव्रगत्या संवर्धमाने ऊर्जा क्षेत्रे नियामकीय संरचना इतोपि सक्षमा पारदर्शियुता च भवेत् इत्यप्यस्ति अस्माकं लक्ष्यम्। तावत् संयुक्त राष्ट्रस्य द्वितीयः अन्ताराष्ट्रीय प्रवासन समीक्षामकञ्च न्यूयॉर्क स्थिते संयुक्त राष्ट्र मुख्यालये आयोजितं गतः। तावत् अस्मिन् अवसरे विदेश राज्यमन्त्री कीर्तिवर्धन सिंहः मंचस्य प्रतिनिधिमण्डलानां प्रमुखान् स्थायी प्रतिनिधीन् अथ वरिष्ठ संयुक्त राष्ट्राधिकारिणः समबोधयत्। कीर्तिवर्धन सिंहः अकथयत् यत् भारतेन 23 संख्याकैः देशैः सह प्रवासिनाम् अवगमनार्थं व्यापकानि द्विपक्षीयानि सहमतिज्ञापनपत्राणि हस्ताक्षरितानि अथ नैकेषु आवागमन प्रसंगेषु विचारविमर्शो विधीयमानो वर्तते इति। विदेश मंत्रालयस्य प्रवक्ता रणधीर जायसवालः उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः निर्देशे खातिक्षेत्रस्य देशैः सह अस्माकं संवादः सततं प्रवर्तमानः वर्तते। अनेन सहैवासौ विदेश सचिवस्य विक्रम मिस्री इत्येतस्य संयुक्तारबामीरात देशस्य यात्राविषये अपि सूचनां प्रादात्। तेन अभिहितं यत् विदेश सचिवः विक्रम मिस्री संयुक्तारबामीरात देशस्य अन्ताराष्ट्रीय सहयोग राज्यमन्त्रिणा भारतस्य च विशेषदूतेन रीम अल हाशिमी इत्यमुना सह अबुधाबी इत्यत्र उच्चस्तरीयं समुपवेशनं विहितवान् अस्ति। तत्र उभाभ्यामपि नेतृभ्याम् उभयदेशयोः व्यापककार्यनीतिकसहमतेः पारस्परिकहितानां वैश्विकप्रकरणानां च समीक्षा विहिता अस्ति इति। Under the direction of Prime Minister Shri Narendra Modi, our outreach to countries in the Gulf region continues. Foreign Secretary Shri Vikram Misri paid an official visit to UAE on 7th May 2026, that is yesterday. During the visit, Foreign Secretary met with the Minister of State and Special Envoy for India, Her Excellency Reem Al Hashimi. He also had a meeting with His Excellency Khaldun Al Mubarak, Managing Director and CEO of Mubadala Investment Company. Foreign Secretary had a detailed meeting with Minister of State and Special Envoy for India, Her Excellency Reem Al Hashimi. They reviewed ongoing bilateral cooperation in several areas. The two sides also exchanged views on the prevailing situation in the West Asia region. उत्तर प्रदेशस्य महाराष्ट्रनगरे आगामिनः अन्ताराष्ट्रीय योग दिवसस्य कार्यक्रमस्य अन्तर्गतं शुक्रवासरे योगाभ्यासस्य आयोजनं समभवत्। देहली स्थितस्य मोरारजी देसाई राष्ट्रीय योग संस्थानस्य सहयोगेन एषः कार्यक्रमः आयोजितः। तावत् कार्यक्रमे 600 छात्राः, शिक्षकाः अथ गणमान्यजनाः उत्साहपूर्वकं भागं स्वीकृत्य योगाभ्यासं कृतवन्तः। मुख्यातिथित्वेन समागतः उत्तर प्रदेश प्रशासनस्य राज्यमंत्री डॉक्टर सोमेंद्र तोमरः अथ विशिष्टातिथित्वेन समायातः राज्यसूचनायुक्तः राजेंद्र सिंहः योगः स्वस्थ जीवनस्य आधारं कथितवन्तौ। इंडोनेशिया इत्यत्र हल्माहेरा द्वीपस्थिते माउंट डुकोनो इत्यभिधे सक्रिय ज्वालामुखी मध्ये शुक्रवासरे विस्फोटः अभवत्। विस्फोटघटनया प्रायः त्रयः पर्वतारोहिणः दिवंगताः अथ 10 जनाः च तत्र अधुना अपि संघर्षरताः सन्ति इत्येवं सूचना प्राप्यते। तान् सुरक्षितं बहिः निस्सारणाय आपातकालीनम् अभियानं प्रचाल्यते। अधिकारिणाम् अनुसारं 9 पर्वतारोहिणः सिंगापुर देशस्य नागरिकाः सन्ति। आरक्षिणाम् अनुसारं दिवंगतेषु 2 सिंगापुर देशस्य नागरिकौ अथ एकश्च
पूर्वी इंडोनेशिया इत्येतस्य टेर्नाटे इति द्वीपस्य निवासी आसीत्। अथेदानीं वैज्ञानिकैः ज्वालामुखी घटनाक्रमेषु वृद्धिं समीक्ष्य एप्रिल मासस्य 17 दिनाङ्कतः एव एतत् क्षेत्रम् आगन्तुकेभ्यः पिहितमासीत्। तत्र स्थानीयजनाः पर्यटकाश्च ज्वालामुखी विस्फोटघटनास्थलात् प्रायः 4 किलोमीटर परिमितं दूरं स्थातुं विनिर्दिष्टाः आसन्। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ नवप्रस्तावे अद्य चिरं रात्रौ यावत् ईरानदेशस्य प्रत्युत्तरं प्रतीक्षते। तावत् संयुक्तराज्यामेरिकादेशेन ईरानदेशाय अस्त्रसम्बद्धसाहाय्यस्य प्रापणाय 10 जनेषु निर्माणेषु च प्रतिबन्धः विहितः वर्तते। सिमरनजीत कौरः साहिल जाधवः इत्याभ्यां लक्ष्यवेध विश्वचषकप्रतियोगितायाः उपान्त्यचक्रे नियतं स्वस्थानम्। अनेन भारतमपि तत्र पदकप्रतियोगितायां प्रवर्तमानम् अस्ति। प्रियाः वार्तावलीवीक्षकाः, संस्कृतजगता सम्बद्धः वार्तावलीति कार्यक्रमः अद्य सायं 7:30 डीडी न्यूज़ वाहिन्याम् अर्थात् अत्रैव प्रसारितः स्यात्। एतस्य कार्यक्रमस्य पुनः प्रसारणं भवन्तः श्वः अर्थात् रविवासरे प्रातः पुनः द्रष्टुं शक्नुवन्ति। पश्यन्तु तावत् कार्यक्रमेण सम्बद्धम् एतत् प्रचारचलच्चित्रम्। आयुर्वेद बोलता है भोजने च अमृतम वारी, कि भोजन के साथ आपको जल लेना है। मुहुर मुहुर वारी पीबेत अभूरी, यदि आप बहुत हल्के हल्के सिप सिप करके पानी पीते हैं तो वो अमृत की भांति कार्य करता है। वार्तावल्याः प्रसारणं शनिवासरे सायं 7:30 अवश्यं पश्यन्तु। पुनः प्रसारणं च रविवासरे प्रातः 7 अवश्यम् अवलोकयन्तु। एतद् वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनरुपस्थास्यामः। तावत् मङ्गलं भूयात्।